నారాయణీయం దశకం 88. ప్రాగేవాచార్యపుత్ర వృతినిశమనయా స్వీయ షట్సూనువీక్షాం కాంక్షంత్యా మాతురుక్త్యా సుతలభువి బలిం ప్రాప్యతే నాచితస్త్వం దాతుః శాపాద్ధిరణ్యాన్ వితకసిపు భవాన్ సౌరిజాన్ కంసభగ్నాన్ ఆనీయైనాన్ ప్రదర్శ్య స్వపదమనయథా పూర్వపుత్రాన్ మరీచేః श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्रं नृपतिं च भक्तिपूर्णं युगपद्वमनुग्रहीतु कामो मिथिलां प्रापितं तापसैः समेतः गच्छन् विमूतिरुभयोर्युगपन्निकेतम् एकेन भूरि विभवैर्विहितोपचारः अन्येन दद्दिनभृतैः च फलौ धनाद्यैः तुल्यं प्रसेदित ददाथ च मुक्तिमाभाभ्याम् भूयो तद्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्या दिति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्यद्बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणे नेति मन्ये नष्टा अष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानामथ तदवसरे द्वारकामापपार्धः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्य प्ररोदं श्रुत्वा चक्रे प्रतिज्ञामनुपहृतसुतः सन्निवेक्ष्ये कृशानुं मानीसत्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तथान्या सुरवरनगरीर्विद्यया साध्य सद्यो मोहोद्योगः क्वति पुष्यन् हुतभुजि भवता तस्मितं वारितोऽभूत् सार्धं तेन प्रतीचिं दिशमति जविनास्यन्यनेनाभियातो लोकालोकं व्यतीतस्तिमिरभरमथो चक्रदाम्ना निरुन्धन् दाम्ना निरुन्धन् चक्रान् सुक्लिष्टदृष्टिं स्थितमत विजयं पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदङ्के तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीसितारं परमिह त्रिषुणामेकवर्मर्दं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमिथ क्षेमरूपम् युवां मामेव द्वावधिकविवृतां तर्हिततया विभिन्नौदं संद्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतानिति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैर्जगदभिरमयन् वृष्टिवंशं प्रपुष्णन् ईजानो यज्ञभेदैरतुलविहृतिभिः प्रीणयन्नेण नेत्राः भूभारक्षेपदम्बात् पदकमलजुषां मोक्षणाय अवतीर्णः पूर्णं ब्रह्मैव साक्षाद्यदुषु मनुजतारूषितस्त्वं व्यलासीः प्रायेण द्वारवत्या ममृतदयितदा नारदस्त्वद्रसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिस्त्वत्पिता
तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमानुद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहिताय याधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैरस्रमैरोग्यभेदैः आर्तिं तीर्त्वा समस्त अमृतपदमगु सर्वलोकाः सत्वं विस्वार्ति शान्त्यै पवन परपते भक्तिपूर्यै च भूयाः। नारायण अखिल गुरो भगवन्नमस्ते।